बटुकभैरवकवचम्। ॐ अस्य श्रीबटुकभैरव कवचस्य भैरव ऋषिः अनुष्टुप् छन्दः बटुकभैरवो देवता मम सर्वाभीष्ट साप्यवे जप जपे विनियोगः। दिव्यवाच भगवन्न सर्ववेतां त्वं देवानां प्रतिकारकं भैरवं कवचं ब्रूहि, भैरवं कवचं ब्रूहि। यदि चास्ति कृपामयी प्राणत्यागं करिष्यामि, यदि नो कथयिष्यसि सत्यं सत्यं पुनः सत्यं सत्यमे न संशय इति दिव्यावचं श्रुत्वा बृहस्पते समप्रभु उवाच कवचं तस्यै देवदेवो महेश्वर। महादेव उवाच कवचं बटुकस्वेद शृणु मत प्राणवल्लभे चण्डिके ततं तत्र सर्वस्यं बटुकस्य विशेषतः तन्त्र मन्त्रक्षरं चैव बटुकस्य स्वरूपकं शङ्खवर्णो द्वितीयो वा बटुकश्च चन्द्रशेखर आपद्धारणो नाम भैरवो परिकीर्तिता। प्रवक्ष्यामि समासेन चतुर्वर्गस्य सिद्धये। ॐ प्रणव कामदं विद्या लज्जाबीजं च सिद्धदं बटुकायेत विज्ञेयो महापातकनाशनम् आपदुद्धारणायेति आपदुद्धारकं नृणां कुरुदयं दयं महेशानि मोहनं परिकीर्तितं बटुकाये महेशानि जपं परिकीर्तितं लज्जाबीजी तथा विद्वान् मुक्तिदा प्रति परिकीर्तितं द्वाविंशत्योऽक्षरो मन्त्रकर्मेण जगदीश्वरी। ॐ शिरसि पातु नित्यं पातु हि कण्ठदेशके बटुको पातु हृदय नाभो अपादुद्धारकम्। बटुको भैरव।